ॐ श्री परमात्मने नमः। ॐ अस्य श्रीमद्भगवद्गीतामालामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीकृष्णः परमात्मा देवता असत्यानन्वशोचस्त्वं प्रज्ञावादां सभाससे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकं। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्ठाभ्यां नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति तर्जनीभ्यां नमः। अछेद्योऽयमदायोऽयमक्लेद्यो स्वस्यैव च इति मध्यमाभ्यां नमः। नित्यः सर्वगतस्थाणुरचलोऽयं सनातन इत्यनामिकाभ्यां नमः। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति कनिष्ठिकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतानि च इति करतलकरपृष्ठाभ्यां नमः। इति करन्यासः। अथ हृदयादिन्यासः। ॐ नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा। अछेद्योऽयमदाह्योऽयमक्लेद्यो शोष्येव च इति शिखायै वौषट्। नित्यः सर्वगतस्थाणुरचलोऽयं सनातन इति कवचाय हूम्। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति नेत्रत्रयाय वौषट्। नानाविधानि दिव्यानि नानावर्णाकृतानि च इति अस्त्राय फट्। श्रीकृष्णवृत्त्यर्थे पाठे विनियोगः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती अष्टादशाध्यायिनी। मम त्वामनुसन्दधामि भगवत् गीते भवावेशिनीं। नमोऽस्तु ते व्यासविशालबुद्धे मुल्लारविन्दा यतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्ना पारिजाताय स्तोत्रवैत्रेकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्माद्रोणतटा जयद्रथजलां गन्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुलां। अश्वत्थामविकर्णघोरमकरां दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजमबलं गीतार्थगन्धोत्कटम् नाराक्षानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनसत्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलं प्रध्वंसिनः श्रेयसे। मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ॐ अथ गीतामाहात्म्यम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। गीता सुगीता कर्तव्या किमन्ये शास्त्रविस्तरैः जा स्वयं पद्मनाभस्य मुखपद्माद् विनिस्मृता। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थवत्सः सुधीर्भुक्ता दुग्धं गीतामृतं महत्। एकं सत्रं देवकी पुत्रगीता मेको देवो देवकी पुत्र एव। एको मन्त्रस्ता शरमानि यानि कर्माप्यकं तस्य देवस्य सेवा।